हरिषे अथो निर्विघ्न परिसमाप्यर्थं श्री महागणाधिपति प्रार्थना पूर्वक पूजा करिष्ये। మీరందరూ శుక్లాంబరధరం చెప్పండి. శుక్లాంబరధరం విష్ణుం శశిభుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। वृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावृताम् मयूकैरहमित्येव विभावये भवानीम्। ध्यायेत् पद्मासनस्ताम् विकसितवदनाम् पद्मपत्रायताक्षीमावाम् पीतवस्त्राम् करकलितलसद्देम पद्माम्बराङ्गे सर्वालङ्कारयुक्तां सकलममयदां वन्दनां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामालिकचुम्बिकस्तूरिका समन्दहासिदेशनां सचरचापपाशाङ्कुशाम् अशेषजनमोहिनीं करुणमालाधूषोज्ज्वलां देवाङ्कुसुमभासुरां जपविदे स्मरेदम्बिकाम्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे प्रिया वरदा वामनयना वारुणी मालविह्वला विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्रस्वरूप क्षेत्रेशि क्षेत्र क्षेत्रज्ञपालिनी क्षय वृद्धिर्विनुर्मुक्ता क्षेत्रपाला समर्चिता।